यक्षप्रश्नः गद्यकथा द्वितीयम् अनुवर्तनं वर्णक्रमः कृष्णवर्णे कथाश्रावणं रक्तवर्णे वैशम्पायनजनमेजयसम्बद्धं नीलवर्णे सम्भाषणं हरितवर्णे लेखिकावचनम् इदानीं पर्यन्तं पाण्डवाः वने सन्ति। नकुलः जलम् आनेतुं गच्छति, न प्रत्यागच्छति। युधिष्ठिरस्य आज्ञया अग्रे सहदेवः गच्छति। अग्रे यत्र नकुलः गतवान् तत्र सहदेवः अपि गच्छति। भूमौ पतितं नकुलं पश्यति। सहदेवः दुःखितः भवति। पिपासा अपि अधिका। जलं पातुम् इच्छति। तदा आकाशात् ध्वनिं शृणोति। हे तात, जलं मा पिब, एतत् मम जलम् अस्ति। हे माद्रेय, अहं प्रश्नान् पृच्छामि, उत्तराणि वद, अनन्तरं जलं पिब, नय च इति। सहदेवः आकाशवाण्याः आज्ञां तिरस्करोति। सः जलं पिबति, पीत्वा भूमौ पतति। अथ युधिष्ठिरः अर्जुनं वदति, तव अनुजौ गतौ, त्वं तौ आनय, जलम् अपि आनय इति। एतत् श्रुत्वा अर्जुनः धनुः खड्गं च गृह्णाति। तथा इति वदति। सरोवरं प्रति गच्छति। अर्जुनः तत्र हतौ अनुजौ पश्यति। दुःखितः भवति। कथं मृतौ इति चिन्तयति। वने सर्वत्र अन्विष्यति। किमपि भूतं तु न पश्यति। जलं पातुम् इच्छति। सरोवरं प्रति धावति। तदा आकाशात् ध्वनिं शृणोति। हे भारत, बलात् जलं पातुं न शक्नोषि। अहं प्रश्नान् पृच्छामि, उत्तराणि वद, अनन्तरं जलं पिब, नय च इति। एवं मा पिब इति सूचितः अर्जुनः कोपेन वदति, अभिमुखम् आगच्छ, अनन्तरं मा पिब इति वद। अहं बाणान् चालयामि, मम बाणैः पीडितः भवसि, तदनन्तरम् एवं न वदसि इति। मन्त्रसाहाय्येन बाणान् वर्षाम् इव चालयति। शब्दम् एव श्रुत्वा अपि अर्जुनः बाणं चालयितुं शक्नोति। आकाशे सर्वत्र बाणान् चालयति। यक्षः वदति, हे पार्थ, एतत् सर्वं किमर्थं? प्रश्नानाम् उत्तराणि वद, अनन्तरं पिब। उत्तरं न वदसि, परन्तु पिबसि चेत् मरिष्यसि एव इति। वैशम्पायनः अग्रे वदति, अर्जुनः बहून् बाणान् चालयति। पिपासा तु अधिका। आकाशवाण्याः आज्ञां तिरस्करोति। जलं पिबति, पीत्वा भूमौ पतति। अनुवर्तिष्यते।